ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शंकरं शंकराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। द्वितीयः श्लोकः, तस्य एकवारम् उच्चारणं कुर्मः। संगः सत्सु विधीयतां भगवतो भक्तिर्दृढा धीयताम् शान्त्यादिः परिचीयतां दृढतरं कर्माशु सन्त्यज्यताम् सद्विद्वानुपसृप्यतां प्रतिदिनं तत्पादुका सेव्यतां ब्रह्मैकाक्षरमर्ध्यतां श्रुतिशिरो वाक्यं समाकर्ण्यताम्। अत्र एतस्मिन् ग्रन्थे भगवान् शंकराचार्यः अस्मान् स्वस्थः कर्तुं प्रयासं करोति। स्वस्थः इति शब्दस्य अर्थः एव अस्ति स्वस्मिन् तिष्ठति इति स्वस्थः, अर्थात अस्माकं वासः अस्मासु एव भवेत्। श्रुत्वा अर्थं श्रुत्वा किंचित् वैपरीत्यं प्रतीयते। वयं तु स्वस्मिन्नेव स्मः, वयं कुत्र बहिः स्मः। परन्तु यदि व्यावहारिकतया पश्यामः तदा वयं तु देहं स्वीकृत्य परिचयं दद्मः। यथा वयं स्वस्य नाम वदामः चेत् नाम तु देहस्य अस्ति। वयं यदि स्वस्य वर्णं रूपं वर्णयामः, अहं सुन्दरः असुन्दरः रूपवान् कुरूपवान्, अथवा अहं गौरवर्णीयः कृष्णवर्णीयः, गौरत्वं कृष्णत्वं यत्किमपि आरोपयामः, एतत् सर्वं तु शरीरस्य। अतः तस्मिन् समये वयं स्वस्मिन् न स्मः, यतः स्वस्य स्वरूपं तु निर्गुणमस्ति, निराकारमस्ति, परमचैतन्यात्मकमस्ति। परन्तु तत्स्वरूपम् अदृष्ट्वा वयम् अस्माकं स्थूलदेहस्य स्वरूपं दृष्ट्वा अस्माकं परिचयं कुर्मः। तस्य अर्थः कः? वयम् इदानीं स्वस्मिन् न स्मः, वयम् इदानीं देहे स्मः। अतः देहस्य समस्याः मम समस्याः भवन्ति। मयि समस्या नास्ति, तथापि अहं समस्यावान् भवामि। तस्य कारणं स्पष्टमस्ति, देहस्य समस्या मम समस्या भवति।
तथैव कदाचित् वयं किम् अद्य बहु उद्विग्नता अस्ति, अद्य शान्तिः न लभ्यते। तस्य कारणं किमस्ति? मनः उद्विग्नमस्ति, अतः अहम् उद्विग्नः। मनसः शान्तिः अर्थात मनसि शान्तिः न अनुभूयते, तस्मात् मयि शान्तिः नास्ति इति प्रतीयते। वस्तुतः मम तु शान्तस्वरूपत्वमेव अस्ति। एवम् इत्यादि लक्षणैः अस्माभिः किं ज्ञायते? तस्मिन् तस्मिन् समये यदा वयं देहं स्वीकृत्य, देहविषयं स्वीकृत्य, देहकष्टं स्वीकृत्य, देहधर्मान् स्वीकृत्य तदनुगुणं अहम् इति चिन्तयामि, तदा अथवा वयम् इति चिन्तयामः, तदा वयं देहे तिष्ठामः। अतः देहे अस्ति इत्युक्ते स्वस्मिन् नास्ति। स्वस्य देहः अस्ति, परन्तु स्वयं तु देहः नास्ति। तद्वत् मनसि अस्ति, बुद्धौ अस्ति। अतः अत्र एतेषां सोपानानां द्वारा भगवत्पादाचार्यः अस्माकं या स्थितिः अस्ति, अर्थात स्वस्मिन् स्थितिः तत्र आनेतुं प्रयासरतः अस्ति। यदि वयम् एतेषु पंचसु श्लोकेषु अंतिमं सोपानं यदस्ति पश्यामः, तर्हि परब्रह्मात्मना स्थीयताम्, परब्रह्मरूपेण तिष्ठतु इत्येव अन्तिमः उपदेशः अस्ति। परब्रह्मरूपेण स्थितिः एव स्वात्मस्थितिः अस्ति, अतः उच्यते स्वस्थः। सामान्य व्यवहार द्वारा यदि पश्यामः, कश्चन रुग्णः अस्ति, ज्वरपीडितः अस्ति, तदानीं वयं वदामः कथमस्ति? सः वदति अहम् अस्वस्थः अस्मि, अर्थात स्वस्मिन् नास्मि। स्वस्मिन् भवति चेत् स्वस्मिन् ज्वरः नास्ति, ज्वरपीडा नास्ति, अतः स्वस्मिन् भवति चेत् ज्वरग्रस्तः न भवति, तस्मात् अस्वस्थः इति वदति। यदि मानसिकम् अस्वास्थ्यमस्ति तर्हि मानसिकदृष्ट्यापि अस्वस्थः। एवं मनसः ये दुर्गुणाः सन्ति ते सर्वेपि अस्वास्थ्यमेव। क्रोधः, ईर्ष्या, रागः, द्वेषः, सर्वे गुणाः मनसः गुणाः सन्ति। अतः एतेषां द्वारा अस्माकं सा स्थितिः यथा भवेत् तदर्थम् अत्र अस्माभिः प्रयासः। प्रतिसोपानं यदा एकैकं सोपानम् अग्रे गच्छामः तदा अस्माकं स्थितिः कथं भवेत् इति आवश्यकं भवति। अत्र इदानीं यत् सोपानम् अस्ति, एतस्मिन् सोपाने उच्यते संगः सत्सु विधीयताम्। सत्सु इत्युक्ते सज्जनेषु। सज्जनेषु अर्थात सज्जनेषु अर्थात ये सद्गुणिनः सन्ति ते, ये सद्गुणिनः सन्ति ते सज्जनाः। अस्तु, सद् इति एषः शब्दः एव सात्विकम् अर्थं सूचयति। अतः वयं किं वदामः? सद्चिन्तनं करोतु, अर्थात सात्विकं चिन्तनं करोतु। सात्विकं चिन्तनम् अर्थात शुद्ध चिन्तनं। सद्विचारं करोतु, अर्थात शुद्ध विचारं करोतु, सात्विक विचारं करोतु। सद्वाक्यं वदतु, अर्थात शुद्ध वाक्यं वदतु, सात्विक वाक्यं भवतु। शुद्धं सात्विकं नाम यस्मिन् अन्ये केपि ईर्ष्यादयः, रागादयः, द्वेषादयः एते केपि न सन्ति, अर्थात निर्मलं, निष्कपटं, निश्चलं यदस्ति तत् सदस्ति। एतादृशाः गुणाः यस्मिन् सन्ति ते एव सन्तः इति उच्यते। सत्सन्तौ सन्तः,
तेव सन्तः सज्जनाः इति उच्यन्ते। अर्थात सद्व्यवहार युक्तः, सद्विचारयुक्तः, सद्शिक्षण युक्तः, सदाचार युक्तः यः जनः अस्ति सः एव साधु इति उच्यते। अतः सः एव सत्। सत्सु अर्थात साधुषु संगः विधीयताम्। इदानीम् एकवारं समग्र श्लोकस्य प्रतिपदमर्थं पश्यामः। तो संगः, संगः इत्युक्ते संगतिः, संसर्गः। सत्सु साधुषु अर्थात सत्पुरुषैः सह संसर्गः, संगतिः इत्यर्थः। विधीयतां क्रियतां, भगवतः ईश्वरस्य आराध्यस्य भक्तिः आराधना, दृढ़ा अचला, आधीयतां ध्रियतां, शान्त्यादिः शान्त्यादि शुभगुणाः, परिचीयतां चयनं संग्रहं क्रियतां, दृढ़तरम् अर्थात अतिदृढ़ं, कर्म अर्थात क्रियमाण प्रवृत्तिः, वयं यानि कार्याणि कुर्वन्तः भवामः, आशु शीघ्रं, संत्यज्यतां हीयताम् अर्थात त्यागं करोतु इत्यर्थः। सद्विद्वान् श्रोत्रिय ब्रह्मनिष्ठः तत्त्ववित्, तदेव सद्विद्वान् उच्यते। उपसृप्यताम् उपगम्यताम्, उपसर्ग पूर्वक स्त्रीय सरणे धातु अस्ति लोट लकारे। उपसृप्यताम् उपगम्यताम् कर्मवाच्ये प्रतिदिनम् अहर्निशम् सर्वदा, अहर्निशम् इत्युक्ते सर्वदा, तत्पादुका तच्चरणौ सेव्यताम् पूज्यताम् अर्थात तच्चरणयोः सेवा क्रियताम् इत्यर्थः, सेवनं क्रियताम् इत्यर्थः। ब्रह्मैकाक्षरं चैतन्य घन परमात्मानं अर्थ्यतां प्रार्थ्यतां, श्रुतिशिरो वाक्यम् उपनिषद वाक्यानि समाकर्ण्यताम् अवधानतया श्रूयताम्। सामान्यः अर्थः कः अस्ति? सज्जनानां संगं करोतु अर्थात सत्संगं करोतु, सत्कथा श्रवणं, सत्पठनं, सद्विचार प्राप्तिः, उपनिषदादीनाम् अध्ययनम् इत्येव अस्ति सत्संगकार्यम्। अनन्तरं तदनन्तरम् ईश्वरे अस्माकं या भक्तिः अस्ति सा भक्तिः दृढ़ा भवेत्, दृढ़तरा भवेत्, दृढ़तमा भवेत्। शान्त्यादि ये गुणाः सन्ति तेषां गुणानाम् अस्माकं जीवने आचरणे उपयोगः भवेत्, आधानं भवेत्। अस्माकं तादृशानि यानि कर्माणि सन्ति, यानि कर्माणि संसारं प्रति दृढ़ताम् आनयन्ति, बन्धनयुक्तानि भवन्ति, तेषां कर्मणां यथा योग्यं त्यागः अर्थात अनिवार्य कर्मणां सेवनं भवतु, परन्तु येषां कर्मणां बहु अनिवार्यता नास्ति ते शनैः शनैः अस्माभिः तानि कर्माणि त्यक्तव्यानि। सद्विद्वान् अर्थात श्रोत्रिय ब्रह्मनिष्ठः अस्ति, सद्गुरुः इति उच्यते, तस्य समीपं गन्तव्यं, प्रणामः, अनन्तरं संशयानां निवारणं करणीयं, किमपि सः उपदिशेत् इति प्रार्थनीयः। सः उपदिशेत् तदर्थं तस्य कृपा अपि आवश्यकी अस्ति, अन्यथा वदिष्यति अद्य न श्वः आगच्छतु अथवा अनन्तरं कारणं तेपि परीक्षणं कुर्वन्ति, वृथा प्रश्नं पृच्छति अथवा जिज्ञासा अस्ति अथवा केवलम् एवमेव अस्ति अद्य मम समीपे आगत्य पृच्छति, श्वः अन्यस्य समीपे ह्यः कुत्रचित् पृष्टवान् आसीत्, एतस्य कार्यमेव अस्ति, सर्वत्र गत्वा स्वस्य विदुषः प्रदर्शनं करोति विद्वत्वस्य। अतः ये विद्वांसः ज्ञानिनः सन्ति, श्रोत्रिय ब्रह्मनिष्ठाः, ते प्रायः मौनेन तिष्ठन्ति, बहु किमपि उत्तरम् अस्तु पश्यामः आगच्छतु एवं। यदि सः प्रसन्नः भवति, सः चिन्तयति न एषः योग्यः अस्ति, विचारकः अस्ति, मुमुक्षुः अस्ति, तदा ते उपदेशमपि कुर्वन्ति। अतः तेषां चरणस्पर्शं कृत्वा आशीर्वादं स्वीकुर्मः, तेषां कृपा प्राप्यते। यथा गुरौ
भक्ति यथा वर्धेत तथा प्रयासः, यथा ईश्वरे भक्ति तथा गुरु भक्ति अस्ति चेत अस्माकं शास्त्र ज्ञानं शीघ्रम् अस्माकं मनसि स्फुरति इति उपनिषद वाक्यमपि अस्ति। एवं चेत तस्य समीपं गत्वा सेवनं कृत्वा तस्य पादस्पर्शं कृत्वा नमस्कारं कृत्वा प्रणामं कृत्वा किं प्रार्थनीयं? कृपया आशीर्वादं ददातु, मम गृहे कः पुत्रः भवेत् अथवा लक्ष्मी आगच्छेत्, उद्योगं प्राप्नुयाम्, तस्य आवश्यकता नास्ति। ब्रह्मैकाक्षरम् अर्थ्यताम्, अर्थात् परमात्मनः ज्ञानम्, आत्मनः ज्ञानं तस्य समीपे प्राप्तुं याचना करणीया। श्रुतिशिरो वाक्यम् एवं यदा याचनां कुर्मः तदा सः अहं ब्रह्मास्मि, तत्त्वमसि इत्यादि महावाक्यानाम् उपनिषदादि वाक्यानां सः श्रवणं कारयति, तेन अस्माकं ज्ञानम् उत्पद्यते। अतः तद् गत्वा तस्य समीपे समाकर्ण्यताम्, तत् श्रोतव्यम् इति अत्र एतानि साधनानि एवं प्रकारेण उक्तानि सन्ति इति सामान्यः अर्थः। इदानीं सद्यः प्रकृतं विषयः अस्ति संगः सत्सु विधीयता, बहु महत्वपूर्णः अंशः अस्ति। यदा अस्माकम् आत्मजिज्ञासा उत्पन्ना, अनन्तरं कोऽहम् इति प्रश्नः यदा अभवत्, अहं कः अस्मि? वस्तुतः मम यथा नाम अस्ति तदनुसारम् अमुककुले गोत्रे उत्पन्नः सः एव अहम्, परन्तु शास्त्राणि वदन्ति एवं तु बहुवारं जन्म जायते, पूर्वमपि किमपि यत्किमपि रूपेण जन्म प्राप्तमासीत् इदानीम् अस्ति, अनन्तरमपि मरणं प्राप्य पुनः जन्म भविष्यति। जातस्य हि ध्रुवो मृत्युः, ध्रुवं जन्म मृतस्य च, भगवता श्रीकृष्णेन उक्तम्। अतः वस्तुतः अहं कः अस्मि? पूर्वजन्मनि यत् नाम आसीत् सः अस्मि, एतस्मिन् जन्मनि यदस्ति तद्, अथवा आगामि जन्मनि पुनः भविष्यति तद् को वा? किं मम एषः वर्णः अस्ति? पूर्वजन्मनि एतत् शरीरं न स्यात्, एषः वर्णः न स्यात्, कदाचित् स्त्री शरीरं भवति, कदाचित् पुरुष शरीरं भवति, अहं स्त्री वा पुं वा पुरुषो वा? एवं प्रश्नाः यदा मनसि भवन्ति तदा तेषां समाधानं प्राप्तुम् अस्माभिः ये विद्वांसः सन्ति तेषां समीपं गन्तव्यं भवति। तत्र गत्वा तैः सह अस्माकं संशयनिवारणं करणीयं भवति। कदाचित् साक्षात् अवसरः नापि लभ्यते, तर्हि यत्र कुत्रापि भगवद्गीता प्रवचनम् अस्ति उत उपनिषत् प्रवचनं प्रचलति, वेदांत श्रवणं कथंचित् अपि यथा प्राप्येत तथा अस्माभिः प्रयासः करणीयः। तदेव अस्ति सत्संगः, तादृशजनानां संगः। अस्माकं समयः, अस्माकं यानि महत्वपूर्णानि कार्याणि सन्ति तानि कार्याणि समाप्य अन्यूनम् अन्यः समयः वृथा न गच्छेत्। तदर्थं वयं यथा तेषाम् अर्थात् तस्य समयस्य उपयोगं कुर्मः तथा अस्माकम् आयोजनं भवतु। तदेव उच्यते संगः सत्सु विधीयताम् इति। इदानीं सत्संगति विषये किञ्चित् चर्चां कुर्मः। सत्संगतिः यदस्ति तेन कः लाभः भवति? सत्संगति विषये बहवः विद्वांसः, आचार्याः, सुभाषितकाराः बहुविधम् उक्तवन्तः सन्ति। एकैकम् अपि सर्वेषां यत् वचनमस्ति तत् स्वीकृत्य प्रवचनं कुर्मः चेत् एक मासः गच्छति, अन्यूनं सामान्यं बहु समयः गन्तुं शक्नोति। परन्तु किञ्चित् अत्र वयं सारांशत्वेन केषाञ्चन कानिचन वचनानि स्वीकृत्य चर्चयामः। त्रिजगति सज्जन संगतिरेका भवति भवार्णवतरणे नौका। अत्र संगति विषये, संगतिः सज्जनानां संगतिः तस्मिन् विषये अत्र उच्यते। त्रिजगति अर्थात् संपूर्ण संसारे लोकत्रये सज्जन संगतिः एका एषा सज्जन संगतिः एव तथा अस्ति भवार्णवतरणे नौका। अर्थात् भवः इत्युक्ते संसारः,
अर्णवः इत्युक्ते समुद्रः, संसाररूपसमुद्रः यः अस्ति, एतस्मिन् संसाररूपसमुद्रे तरणाय सज्जनसङ्गतिः नौका इव अस्ति। अर्थात् संसारसागरं तारयति, पारं करोति। संगतिः कथं? यतः संगति द्वारा एव सत्कथन सत्श्रवण द्वारा एव सद्वचनानां सेवन द्वारा एव अस्माकं आत्मस्वरूप विषये, आत्मा विषये, परमात्मा विषये, जगत् विषये या वास्तविक स्थितिः अस्ति तस्य कल्पना भवति, ज्ञानं भवति। अतः सत्संगतिः नौका इव अस्ति। सतां सद्भिः संगः कथमपि हि पुण्येन भवति। सताम् इत्युक्ते सज्जनानां, सद्भिः ये सज्जनाः सन्ति, अर्थात् यः संगं करोति सोऽपि सज्जनः, यस्य संगं करोति सोऽपि सज्जनः। अतः वयं यदि तादृशं कञ्चित् पुरुषं प्रतिगच्छामः, यः ज्ञानी अस्ति, विचारवान् अस्ति, सद्वृत्तिधारकः अस्ति, तस्य समीपं गत्वा संसारस्य अन्य विषये चर्चा न भवति। तदानीं केवलं ज्ञानरूप चर्चा एव भवति। अतः तां चर्चां यः श्रोतुं गच्छति सः अपि सद्वृत्तिवान् अस्ति, तां चर्चां यः करोति, श्रावयति, सोऽपि सद्वृत्तिवान् अस्ति। अतः सज्जनानां सज्जनैः सह संगः इति सतां सद्भिः संगः। कथमपि हि, अर्थात् येन केनापि प्रकारेण किंचिन् मात्रमपि यदि संगः जातः तत् पुण्यप्राप्तये एव भवति, तत्र वृथा समयनाशः नास्त्येव। भगवान् शंकराचार्यः अपि वदति चर्पटि पंजरिका स्तोत्रे, सत्संगत्वे निस्संगत्वं, निस्संगत्वे निर्मोहत्वं, निर्मोहत्वे निश्चलतत्वं, निश्चलतत्वे जीवन मुक्तिः। पश्यतु, सत्संगः जीवन मुक्ति पर्यन्तं नयति। सत्संगत्वे निस्संगत्वम् अस्ति, अर्थात् यदा वयं सत्संगं कुर्मः तदा अस्माकं अन्यविध व्यवहाराणां कर्तनं भवति, वृथा संसर्गः संपर्कः समाप्तः भवति। दिने सहस्रं जनाः मेलनं कुर्वन्ति, तेषु इदानीं केवलं द्वित्राः ये सज्जनाः सन्ति ते एव आगच्छन्ति, तैः सह एव मेलनम्, अन्ये सर्वे गताः। अतः किम् अभवत्? निस्संगत्वं प्राप्तं, वृथा संगतिः गता। मंदं यः आचार्यः अस्ति सः अपि पूज्यः भवति, अतः तस्य संगत्वमपि संगैव, अर्थात् संसारे पातितुं पातयितुं च न भवति। तस्मात् किं भवति? निस्संगता प्राप्यते। यतः केवलम् अध्यात्म विषये, आत्म विषये चिंतनं प्रचलति। निस्संगता यदा प्राप्यते तदा किं भवति? निर्मोहत्वं प्राप्यते। अर्थात् पश्यतु, प्रेम इति शुद्धं, परन्तु तदेव प्रेम, मया पूर्वम् उक्तमासीत् उदाहरणेन, तदेव प्रेम यदि आसक्ति रूपेण भवति तदा मोह इति उच्यते। वास्तविकं ज्ञानम् अस्ति चेत् मोहः न भवति। अतः निस्संगत्वेन निर्मोहत्वस्य प्राप्तिः, निर्मोहत्वं प्राप्तं चेत् निश्चलतत्वं प्राप्यते। अर्थात् जगतः ये विषयाः सन्ति तान् प्रति अस्माकं यदा मनः मुक्तं भवति, ते विषयाः यदा अस्माकं मनसि प्रवेष्टुं नार्हन्ति, तदा अस्माकं केवलम् आत्मतत्त्वमेव तिष्ठति। आत्मतत्त्वम् एव निश्चलतत्त्वम् अस्ति। अन्यानि सर्वाणि तत्त्वानि अनात्मतत्त्वानि सन्ति, तानि सर्वाणि चलतत्त्वानि सन्ति। अतः निर्मोहता प्राप्त्यनन्तरमेव निश्चलतत्त्वस्य प्राप्तिः अस्ति। निश्चलतत्त्वं प्राप्तं चेत् कार्यं समाप्तं, जीवनमुक्तिः। अनन्तरं जीवने कुत्रापि बन्धनमेव नास्ति।
कथं बहु सरलतया भगवान् शङ्कराचार्यः एकैकं सोपानं केवलम् एकस्मिन् श्लोके एव दर्शितवान्। इदानीं 40 साधनानां द्वारा यत् पठनीयम् अस्ति तदेतदेव अस्ति। सत्सङ्गत्वं तस्मात्, निस्सङ्गत्वं निस्सङ्गत्वात्, निर्मोहत्वं निर्मोहत्वात्, निश्चलतत्वं निश्चलतत्वं चेत् समाप्तं। जीवन्मुक्तिः स्वात्मना परब्रह्मात्मना स्थितिः भवति। एवं पश्यामः चेत् केनचित् कविना उक्तं सत्सङ्गतिः कथय किं न करोति पुंसां, वदतु पुरुषाणां कृते सत्सङ्गतिः किं किं न साधयति, अर्थात् सर्वमपि साधयितुं शक्नोति। पश्यतु अन्यदपि उच्यते, जाड्यं धियो हरति सिञ्चति वाचि सत्यं, मानोन्नतिं दिशति पापमपाकरोति, चेतः प्रसादयति दीक्षुतनोति कीर्तिं, सत्सङ्गतिः कथय किं न करोति पुंसाम्। सत्सङ्गतिः पुरुषाणां कृते किं किं न करोति। पश्यतु, जाड्यं धियः हरति, धियः जाड्यं हरति अर्थात बुद्धेः जड़तां हरति, सूक्ष्म बुद्धिः जायते उत्पद्यते। वाचि सत्यं सिञ्चति अर्थात अस्माकं यद् वाक्यम् अस्ति तद् वृथा न भवति, सत्यं वाक्यं सत्यताम् आनयति। वृथा वक्तुम् अस्माकम् आयासः सर्वथा निर्गच्छति। मानोन्नतिं दिशति अर्थात अस्माकं मानः अर्थात जनाः अस्मान् प्रति स्वीयां दृष्टिं परिवर्तयन्ति। यदा अस्माकं विचारेषु सद्भावाः वर्धन्ते तदा सर्वत्र अस्माकं कीर्तिः प्रसारं प्राप्नोति। तत् कथं भवति? जनानां स्वाभाविकतया अस्मान् प्रति विचाराय या दृष्टि भवति सा दृष्टि परिवर्तिता भवति। स्वयमेव सा दृष्टि कीर्तिरूपेण परिवर्त्यते। पापम् अपाकरोति, मनसि ये केपि भावाः ईर्ष्यादयः सन्ति ते स्वयमेव स्वाभाविकतया दूरं गच्छन्ति। चेतः प्रसादयति, मनसः प्रसन्नताम् आनयति। कीर्तिं दीक्षु तनोति, सर्वत्र अस्माकं कीर्तिः यशः प्रसारयति। एवं पश्यामः, अत्र तु केवलम् उपलक्षणत्वेन वाक्यानि उक्तानि। पश्यामः चेत् सत्संगति द्वारा किं किं न भवति। मम अनुभवः अस्ति, भगवद्गीता श्रवणाय बहवः आगच्छन्ति। अहं यदा उपनिषद अध्ययनं करोमि स्म, मम गुरोः समीपे, गुरुमातुः समीपे आसम्, तदा बहूनां साधकानां प्रत्यक्षम् 8 वर्षेषु अहं परिवर्तनं दृष्टवान् अस्मि। केचन साधकाः तादृशाः आसन् येषां गृहे बहु दुर्व्यवहारः आसीत्, क्रोधः, प्रतिदिनं कलहः। परन्तु मन्दं यदा ते श्रवणम् आरब्धवन्तः, भगवद्गीता श्रवणम् आरब्धवन्तः, आगताः, तदा तेषां जीवने अहं महत् परिवर्तनं दृष्टवान्। प्रत्यक्षम् इदानीमपि तेषां गृहे तथा शान्तिः अस्ति। पुत्राः, पुत्र्यः, गृहे अन्ये सदस्याः, सर्वेषां तथा परस्परम् इदानीं न केवलं स्नेहः परन्तु आचरणमपि तथा अस्ति, येन अन्ये जनाः अपि तद् दृष्ट्वा स्वस्य जीवने परिवर्तनम् आनयन्ति। तेषां द्वारा तेषां जीवनं दृष्ट्वा अत्र भगवद्गीता श्रवणेन किं लभ्यते इति मनसि यदा जिज्ञासा उत्पन्ना तद् द्रष्टुम् आगताः। एवं तेऽपि साधकाः अभवन्। अतः सत्संगति द्वारा कथं परिवर्तनं भवति तस्य कृते एव अग्रिमश्लोकः अस्ति। दूरीकरोति कुमतिं विमलीकरोति, चेतश्चिरन्तनमघं चुलुकीकरोति,
भूतेषु किंच करुणां बहुलीकरोति संगः सतां किमु न मंगलमातनोति। सतां संगः सज्जनानां संगः किमु न मंगलमातनोति। जीवने किं सुखं नानयति, किं मंगलं नानयति। अर्थात सर्वं जीवनं मंगलमयं करोति, कुमतिं दूरीकरोति, कुबुद्धिः दूरं गच्छति, सद्बुद्धिः उत्पद्यते, विमलीकरोति, चेतः मनः मनः विमलं करोति। अर्थात मनसः रागाः द्वेषाः ये षड्रिपवः सन्ति ते दूरं गच्छन्ति, मनः प्रसन्नताम् अनुभवति, विमलं भवति, शुद्धं भवति। अघं चेतस् दूरीकरोति कुमतिं, चेतः विमलीकरोति, चिरन्तनम् अघः चुलुकीकरोति, चेतः चिरन्तनं विमलीकरोति सर्वदा, अनन्तरम् अघः अपि चिरन्तनं चुलुकीकरोति। अघम् अघम् इत्युक्ते पापं, पापं चुलुकीकरोति इत्युक्ते किञ्चिन् मात्रं महत् पापं, पापानां राशिः अस्ति चेदपि तत् समाप्य सामान्यं केवलं नखपर्यन्तं यथा तिष्ठति तावदेव चुलुकीकरोति, अर्थात् समापयति। भूतेषु किंच करुणां बहुलीकरोति, सर्वप्राणिनां प्रति, सर्वप्राणिनः प्रति करुणाम् उत्पादयति। करुणा कारणात् व्यवहारे परिवर्तनं भवति। अर्थात सत्संगति द्वारा किं किं न प्राप्यते इति उक्तम्। एवं तात्पर्यं किमस्ति, सतां संगः पारस्मणिः इति उच्यते। यथा पारस्मणिः लौह संपर्कं यदा प्राप्नोति तदा लोहः अपि, अर्थात पारसमणि समीपं यदा लोहः गच्छति पारसमणेः स्पर्शम् अपि करोति तदा लोहः अपि सुन्दरतां प्राप्नोति। इत्युक्ते सुवर्णः भवति, गोल्ड रूपेण परिवर्त्यते। एतत्तु सामान्य पदार्थानां कृते पारस्मणि अस्ति, अस्माकं सर्वेषां जीवनेपि तथा अस्ति। सज्जनाः पारसमणि सदृशाः भवन्ति, तेषां समीपं गत्वा उपवेशनेन तेषां मनसि या शान्तिः अस्ति, या विद्वत्ता अस्ति, ये गुणाः सन्ति, तेषां गुणानां प्रभावः तथा प्रसरति। तस्मात् तत्र गत्वा उपवेशन मात्रेण शान्तिः लभ्यते। पुनः यदि तेषां समीपतः अस्माकं जिज्ञासा समाधानं कुर्मः, प्रश्नानां निवारणं कुर्मः, तत्र गत्वा यदि श्रवणं कुर्मः, आत्मज्ञानं प्राप्तुं प्रयासं कुर्मः, तदा तस्मात् अस्माकं सम्पूर्णं जीवनम् आमूलचूल परिवर्तितं भवति। अतः तेषां केवलं संपर्कमात्रम् एव अस्माकं जीवने परिवर्तनस्य कारणं भवति। एवं सत्संगतेः एषः प्रभावः अस्ति। वयं जानीमः यथा वाल्मीकिः आदौ लुण्ठकः आसीत्। सः लुण्ठनं कृत्वा ये यात्रिकाः गच्छन्ति स्म अथवा व्यापारं कर्तुं यदा सार्थः गच्छति स्म तदा सम्पूर्णं सार्थं ते तथा पीडयन्ति स्म। सर्वान् ताडयित्वा तेषाम् आभरणानि, नाणकं, धनं सर्वं सः लुण्ठते स्म। एकवारं नारदः तत्र आगत्य वदति, भवान् एतत् सर्वं किमर्थं करोति? सः उक्तवान्, एतत् अहं मम परिवाराय करोमि। भवान् भवतः परिवाराय करोति, परन्तु भवान् एकं पापमपि सङ्ग्रहति। भवतः धनस्य भोगं तु परिवारजनाः करिष्यन्ति, परन्तु पापस्य भोगं तु केवलं भवता एव करणीयं। ते करिष्यन्ति वा इति? सः वदति, निश्चयेन करिष्यन्ति। मम आनीतं यत् धनमस्ति मद्वारा तस्य उपयोगं कुर्वन्ति चेत्
मया यद् अर्जितं पापमस्ति तस्यापि ते उपयोगं करिष्यन्ति। तदा सः वदति एकवारं पृष्ट्वा आगच्छतु। वाल्मीकिः वदति अहं प्रष्टुं गच्छामि, भवान् बहु चतुरः अस्ति, पलायनं करिष्यति। सः उक्तवान् भवान् बन्धनं कृत्वा गच्छतु। नारदम् एकस्मिन् वृक्षे बन्धनं कृत्वा गच्छति। अनन्तरं गृहजनान् यदा पृच्छति ते गृहजनाः वदन्ति तथा तु न शक्यते एव। अन्येपि ये ज्येष्ठाः ग्रामे तेपि वदन्ति पापकर्मणां भोगः तु अस्माभिः एव करणीयः भवति। वयं यत्किमपि आनयामः अन्येभ्यः दद्मः, धनस्य भोगः तु सर्वैः कर्तुं शक्यते, परन्तु पापकर्मणां भोगः तु स्वयमेव। तदा तस्य बुद्धिः परिवर्तिता। नारद समीपम् आगत्य क्षमां प्रार्थयित्वा सः ततः एव मन्त्रं स्वीकृत्य आरब्धवान्। तस्य जीवनं परिवर्तितं। वाल्मीकिः ऋषिः जातः। रामायणस्य आदि कविः रचयिता सः एव वाल्मीकिः। एवं वयं द्रष्टुं शक्नुमः कथं परिवर्तनं भवति। अतः उच्यते स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यम्। उपनिषद्वाक्यमस्ति स्वाध्याय प्रवचनादयः सन्ति, तत्र अस्माभिः कदापि प्रमादः न करणीयः। अर्थात् किमस्ति, आध्यात्मिक ग्रन्थानाम् अभ्यासः करणीयः। आध्यात्मिक ग्रन्थानाम् अभ्यासं कुर्मश्चेत् तेन तद्वारा आध्यात्मिक ग्रन्थानाम् अभ्यासद्वारा अस्माभिः किमपि पठ्यते, यत् पठितमस्ति तदेव यदि वयम् अन्येभ्यः ये केपि अस्माकं समीपम् आगच्छन्ति, अतः जनाः यदा पश्यन्ति एषः आध्यात्मिक पथि अस्ति, मार्गे अस्ति, एतस्य योगाभ्यासः अस्ति, तदा जनाः आगत्य अन्यूनं मामपि किञ्चित् योगं पाठयतु, मामपि किञ्चित् प्राणायामं पाठयतु। प्राणायाम माध्यमेन, योग माध्यमेन तस्य अन्तः शुद्धि भवति। शास्त्रं किञ्चित् शृणोति तदा इतोपि श्रोतुम् इच्छा भवति। तस्मात् इदानीं यद्यपि अहं केवलं शास्त्रश्रवणं कुर्वन्नेव अस्मि, परन्तु यत्किमपि श्रुतमस्ति तदपि अन्येभ्यः यदि दद्मः, तेन तस्य जीवने परिवर्तनस्य आरम्भः भवति, परन्तु मम जीवने तस्य ज्ञानस्य दृढता भवति। अतः सदा सर्वदा आध्यात्मिक ग्रन्थानाम् अभ्यासः करणीयः, अभ्यासः कारणीयः अपि। तदर्थं किमुच्यते, स्वाध्याय प्रवचनाभ्यां। स्वाध्यायः अपि प्रवचनमपि, अर्थात् स्वयं अध्ययनं कुर्मः, अन्येभ्यः अपि वयं पाठयामः, प्रवचनमपि कुर्मः। तेन तेषां जीवने अपि यथा अहं सुखस्य आनन्दस्य अनुभूतिं कुर्वन्नस्मि, तथा ते अपि सुखस्य आनन्दस्य अनुभूतिं कुर्वन्तु इति अभिप्रायः भवेत्। एवं क्रियते चेत् अस्माकं सत्सङ्गतिः फलम् आनयति। सत्सङ्गतिः यदा फलम् आनयति तर्हि तस्मात् कारणात् वयं यस्मिन् विचारे स्मः, आत्मचिन्तने स्मः, तत् यत् ज्ञातमस्ति तद् अस्माकम् इतोपि दृढं भवति। अनन्तरम् ईश्वरविषये यदा अस्माकं स्पष्टकल्पना भवति, तदा ईश्वरविषये अस्माकम् इतोपि भक्तिः वर्धते। भक्तिः यदा वर्धते तदा एवं प्रकारेण सा भक्ति इतोपि वर्धनीया। तदर्थम् अग्रिमसोपाने भगवता उच्यते भगवतः भक्तिः दृढा आधीयताम् इति। दशमः सोपानः, दशमसाधना अस्ति। भगवतः अर्थात् ईश्वरं प्रति अस्माकं भक्तिः दृढा भवेत्। दृढा भवेत् इति किमर्थम् उच्यते, यतः यदि सामान्यं व्यवहारं पश्यामः, यथा अस्माकम् इष्टदेवः अस्ति शिवः, विष्णुः अथवा देवी, तान् प्रति अस्माकं या श्रद्धा अस्ति, सामान्य श्रद्धा अस्ति। इदानीं केवलं द्वित्रान् श्लोकान् वदामः, किञ्चित् पुष्पम् अर्पयामः, अथवा किञ्चित् पंचोपचारं
दशोपचारं वा षोडशोपचारं किमपि कुर्मः, पूजां कुर्मः। परन्तु यदि समयं दृष्ट्वा प्राप्य तादृश ग्रन्थस्य किञ्चित् पठनं कुर्मः। उदाहरणं यथा विष्णुं प्रति श्रद्धा अस्ति, श्रीमद्भागवतस्य अध्ययनं कुर्मः, भागवतस्य भिन्न भिन्न कथानाम् अध्ययनं कुर्मः, विष्णुपुराणस्य अध्ययनं कुर्मः। बहव्यः कथाः सन्ति, तासां कथानाम् अध्ययनेन विष्णुः ईश्वरः कः इति, भक्तिः कथं भवति, कथं भक्ताः जाताः, एवं यदा अस्माकं पठनम् अध्ययनं किञ्चित् वर्धते तदा आराध्यं प्रति, तं देवं प्रति अस्माकं या भक्तिः अस्ति सा भक्तिः इतोपि वर्धते। वर्धिता भक्तिः इतोपि पूजा समये, आरंभे किम् आसीत्? आरंभे वयं केवलम् एकं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगन इति वदामः। परन्तु यदा एकवारं विष्णु विषये अस्माकं स्पष्टकल्पना भवति तदा शान्ताकारम् इति शब्दं श्रुत्वा विष्णोः ध्यानस्थितेः स्मरणं भवति। विष्णुः शेषशय्यायां यदा अस्ति, शयानः अस्ति, तदानीमपि तस्य आकारः शान्तरूपेण। यदा लक्ष्मी अस्ति, पादसेवां कुर्वती अस्ति, तदानीमपि तस्य मुखे शान्तिः, आकारः शान्तरूपेण एव, शान्ताकारः एव। यदा देवः कश्चन आगत्य समस्यां वदति तदानीमपि शान्ताकारः। विष्णुः यदा कस्यचित् दैत्यस्य हननं करोति तदानीमपि तस्य आकारः शान्ताकारः एव। मूलं तु आकारः सः एव। अतः शान्ताकार श्लोक उच्चारण समये विष्णोः सा आकृतिः स्मरणे आगच्छति। पूर्वं तु केवलं शान्ताकारम् इति कथनमात्रमेव आसीत्। भुजगशयनं वदामः तदानीं शेषशय्यायां शयनं तत्स्वरूपस्य स्मरणं भवति, अर्थात् द्विधा लाभः भवति। पूर्वं केवलम् उपचारमात्रमासीत्, इदानीं मनसा उपचारः, अर्थात् मनसि विष्णोः प्रतिक्षणं पूर्णचिन्तनं, पूर्णस्थितिः अस्ति। अनन्तरं काया शरीरं यदस्ति तद्वारा वयम् उपचारं कुर्मः, अर्थात् मनसा वाचा कर्मणा। पूर्वं केवलं कर्मणा वाचा, अर्थात् तस्मिन् समये पुष्पार्पणं कर्मणा, वाक्योच्चारणं वाचा। इदानीं मनसापि वाचापि कर्मणापि देहेनपि अस्ति, अनन्तरम् इंद्रियादिभिः द्वारा अपि अस्ति, अंतरिंद्रिय द्वारा अपि अस्ति। अर्थात् संपूर्णम् अस्माकम् अस्तित्वम् ईश्वरचरणयोः ईश्वराधाने अस्ति। एवं भक्तिः दृढा भवति इति सामान्यम् अस्ति। अन्यदपि अत्र वेदांत मार्गे अन्यदेकं चिन्तनीयः अंशः भवति। यद्यपि तस्मिन् अंशे अनन्तरं विस्तृततया चर्चां कुर्मः, परन्तु इदानीं केवलं प्रवेशं कारयामि। प्रवेशः इत्युक्ते विष्णुः अर्थात् ईश्वरः, ईश्वरः अर्थात् सगुण साकारः। यः निर्गुण निराकारः ईश्वरः परब्रह्म परमात्मा, सह एव परब्रह्म परमात्मा यदा मायया सह भवति, माया सहितः भवति, माया गुणात्मिका अस्ति, त्रिगुणात्मिका। तस्मात् त्रयः गुणाः मायायां ये सन्ति, त्रिगुण सहिता माया यदा ईश्वरस्य उपाधिः भवति
तदा सः अर्थात निर्गुण परमात्मना यदा परमात्मना उपाधि भवति तदा सः एव निर्गुण निराकारः ईश्वरः सगुण साकारः इति उच्यते। तदा उपाधि रूपेण यथा विष्णुः इत्युक्ते चतुर्भुजः विष्णुः, प्रतिहस्तं प्रतिभुजं कमलं चक्रम इत्यादि शंखम इत्यादि इत्यादयः भवन्ति। पीताम्बरं धृतवान् अस्ति, अमुकं स्वरूपम् अस्ति। सः एव निर्गुण निराकारः ईश्वरः यदा शिवरूपेण तदा सगुण साकारः शिवः इति, देवी रूपेण तदा लक्ष्मी सरस्वती पार्वती इत्यादि, सृष्टिकर्ता रूपेण ब्रह्मा। अर्थात अस्माभिः सगुण साकारस्य ईश्वरस्य यदा चिन्तनं क्रियते तदा तस्य वास्तविकं स्वरूपं किम् अस्ति इति चिन्तनीयं भवति। वास्तविकं स्वरूपं तु निर्गुण निराकारः एव। तद् यदा चिन्तयामः तदानीं तदेव उच्यते तत्पदार्थ विवेकः, अर्थात ईश्वर पदार्थ विवेकः। तत्पदार्थः त्वं पदार्थः, त्वम् इत्युक्ते जीवात्मा, तत् इत्युक्ते परमात्मा। तो जीवात्मा इति पदार्थः त्वं पदार्थः, परमात्मा इति पदार्थः तत्पदार्थः। द्वयोः यदा विवेकः भवति तदा अन्ततो गत्वा एतत् स्पष्टं भवति यत् चैतन्य घन परमात्मा एव आत्मत्वेन अस्ति। अतः आत्मत्वेन यदा वयं चिन्तनं कुर्मः तदा आत्मनः प्राप्तिः परमात्मनः प्राप्तिरेव, उत परमात्मनः प्राप्तिः आत्मनः प्राप्तिरेव इति भवति। अतः तस्मिन् विषये आत्मस्थितिः यदा प्राप्तव्या अस्ति तत् कथम् आत्मस्थितिः प्राप्ता भवेत् तदर्थम् एव उपनिषदादि अस्मान् सूचयन्ति, मार्गं दर्शयन्ति, तेषां निर्देशः अस्माकं जीवने प्राप्यते। अतः तद्विषये वयम् अनन्तरं विस्तृततया चिन्तनं करिष्यामः। इदानीं यदि केचन प्रश्नाः सन्ति तर्हि वयं प्रष्टुं शक्नुमः। यतः पूर्वश्लोकः अपि एकवारं समाप्तः, इदानीं नूतनः श्लोकः आरब्धः। भवन्तः कृपया स्वस्य मुखमपि दर्शयन्तु, वीडियो उद्घाटयितुं शक्यते। अनन्तरं ये केऽपि प्रश्नाः सन्ति तेषां समाधानं पश्यामः। स्वामीजी नमो नमः। नमो नमः। नमो नमः। प्रथम श्लोके सत्संगति निस्संगत्वम्। सत्संगत्वे निस्संगत्वम्। आम्, कृपया। सत्संगत्वे निस्संगत्वम्। संगत्व भवति सत्संगत्वे। संगति विषये किञ्चित् वदन्तु। किमस्ति, सामान्यतः अस्माकं जीवने वयं पश्यामः तर्हि बहूनां संगः अस्ति, परन्तु ते बहवः सन्मार्गचिन्तकाः तु न सन्ति। ये तु अस्माकं व्यावहारिक जीवने उद्योगरताः सन्ति। केचन केवलं स्वार्थम् अधिकृत्य कार्यं कुर्वन्ति, अतः तेषाम् अस्माकं समीपे अपेक्षा केवलं स्वार्थपूर्त्यर्थं भवति। तेषां संगः अपि संगः उच्यते। तेषां संगः अपि संगः उच्यते। इदानीं सः यः संगः अस्ति सः संगः अन्ततो गत्वा अस्मान् कुत्र स्थापयति? पुनः संसारे एव स्थापयति। फॉर एग्जाम्पल, कस्यचित् इंट्रेस्ट यदि शेयर मार्केट मध्ये अस्ति, तस्य समीपम् उपविशामः चेत् सः तदेव वदति। कदाचित् वयं किञ्चित् विषयं परिवर्तयामः, किञ्चित् कालं सः अस्मान् शृणोति, पुनः सः शेयर मार्केट मध्ये आगच्छति। अतः एतत् एकम् उदाहरणं पश्यामः चेत् सर्वेषाम् अस्माकं कति जनानां दर्शनं प्रतिदिनं भवति। तेषु कानिचन दर्शनानि
पर्टिक्युलर् समये अनन्तरं 12 घण्टासु 8 घण्टासु निश्चयेन एकवारं भवति। आम् कानिचन दर्शनानि मुखदर्शनानि कदाचित् सप्ताहे मासे भवति, कानिचन एकवारं भवति, द्वितीयवारं न भवति, परन्तु सर्वेषां दर्शनमपि अस्माकं सङ्गः एव अस्ति। तैः सह अस्माकं सम्पर्कः इत्युक्ते लैक् दट् मोबैल् नेट्वर्क्, भवतः हस्ते मोबैल् अस्ति, तस्य नेट्वर्क् अस्ति, सङ्गः अस्ति, ओके, कनेक्षन्। इदानीं तैः सर्वैः सह अस्माकं कनेक्षन्, इदानीं तत् कनेक्षन् किं करोति, तत् कनेक्षन् तेषां विचारेषु अस्मान् स्थापयति। इदानीं ततः किञ्चित् विपरीतम्, एकः कश्चन श्रोत्रिय ब्रह्मनिष्ठः विद्वान् अस्ति, यः भागवत कथा, उपनिषद्, भगवद्गीता इत्यादि ग्रन्थानाम् अध्ययनं करोति। इदानीं तस्य समीपं यदि गत्वा उपविशामः, सः शेर् मार्केट् विषये वदिष्यति वा? न, कदापि न। उद्योग विषये वदिष्यति वा? नैव। इत्यादिकं सः वदति चेत् किं वदति, किमपि कार्यमस्ति वा, भवान् अत्र आगतवान् अस्ति, बहुदिनानाम् अनन्तरं दर्शनम् अभवत्, वयं किं वदामः, कार्यं किमपि नास्ति, केवलम् एवमेव आगतवान् अस्मि। इदानीम् एवमेव आगतवान् इति पश्यति चेत् सः कां चर्चां करोति, सः भागवत चर्चां करोति, यत् पठति तदेव वदति। इदानीं तस्य भागवत चर्चां श्रुत्वा मनसि अस्माकं किञ्चित् रसः उत्पन्नः। उदाहरणं यथा अहं मम जीवने एकां घटनां वदामि। अहम् एकवारं मम गुरोः समीपम् एकां कथां श्रुतवान्। कथायाः भावः एवमस्ति, एकः कृषकः आसीत्, सः कृषकः कृषिकार्यं करोति स्म। तदा कश्चन एकः मादृशः सन्यासी तेन मार्गेण गच्छति स्म, पिपासा आसीत्, अनन्तरं किञ्चित् जलम् इष्टवान्, तदा तस्य समीपे जलम् आसीत्। सः बहु उत्तमः सज्जनः कृषकः, सः उक्तवान् आगच्छतु, इदानीं मध्याह्नकालः अस्ति, भवान् किमपि भिक्षां प्राप्तवान् अस्ति इति, किञ्चित् आगच्छतु, मम समीपे अस्ति, किञ्चित् किञ्चित् स्वीकुर्मः। अतः सः सन्यासिने अपि ददाति, स्वयमपि खादति, जलमपि सन्यासी पिबति। अनन्तरं सन्यासी वदति, भवान् एतत् कृषिकार्यमेव करोति अथवा अन्यदपि किमपि करोति? तदा सः वदति, अहं तु एतदेकमेव कार्यं करोमि, अन्यत् किमपि न जानामि, भवान् वदतु किं करणीयमिति। तदा सः वदति, भवान् एकं कार्यं करोतु, भवतः नामस्मरणमपि किञ्चित् करोतु। सः नामस्मरणं मनसि मन्त्रः किमपि न तिष्ठति, यदि नाम स्मरणं करणीयं चेत् किमपि बहु सरलं नाम ददातु। सरलं नाम इत्युक्ते किं? तदा सः सन्यासी वदति, अस्तु भगवान् विष्णुः अस्ति, सः बहु कठिनं न वदतु, सरलं। तदा सः वदति, अस्तु अघमोचन। सः किं वदति? अघमोचन इति वदतु। सः अघमोचन शक्यते, कारणम् अघमोचन मध्ये बहु मात्राः न सन्ति, तालव्यषकारः, मूर्धन्यषकारः किमपि स्मरणीयं नास्ति। अघमोचन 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 इति करोति। नास्ति तत् करोमि। सः आदिनं कार्यं करोति, अघमोचन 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 इति आरब्धवान्। तदा विष्णुः पश्यति, अनन्तरं प्रसन्नः भवति, अस्तु सन्यासिना एकम् उत्तमं कार्यं कृतं, मम एकः पूर्वजन्मनि भक्तः आसीत्, भक्तिमार्गे आनीतः। तदानीं केचन आगत्य वार्तालापं कुर्वन्ति, तदा सः तान् दूरं करोति, ऐ तिष्ठतु, इतः गच्छतु। किमर्थम्? अहं वार्तालापं करोमि चेत् मम विस्मरणं भविष्यति, अहं पुनः नाम किं वदिष्यामि इति। एवं चेत् सः मध्ये किञ्चित् कार्यमागतं, तस्मिन् समये तस्य स्मरणं गतम्, अतः यस्य भयमासीत् तदेव अभवत्, सः नाम विस्मृतवान्। यदा नाम विस्मृतवान् तदा किं करोमि, अतः अन्ततो गत्वा बहु कष्टेन स्मरणे आगतं, तदा घमोचन इति अकारं विस्मृतवान्,
अघमोचन इति अकारं विस्मृतवान्, घमोचन इति स्मरणे आगतम्। घमोचन। घमोचन, अतः सः घमोचन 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 इति आरब्धवान्। तदा तत् श्रुत्वा विष्णु उच्चैः हसितवान्। यदा उच्चैः हसितवान्, लक्ष्मी पादसेवायाम् आसीत्, पृष्टवती किम् अभवत् स्वामिन्, किमर्थं भवान् उच्चैः हसति? विष्णुः उक्तवान्, पश्यतु, अद्य मम एकं नूतनं नाम अभवत्। मम सहस्रं नामानि सन्ति, अगणित नामानि सन्ति, परन्तु तेषु तद् लिस्ट् मध्ये एतदेकं नाम नास्ति, एतत् नूतनं नाम आगतं। किं तदा? घमोचन इति। अनन्तरं सः यदा उक्तवान्, उच्चैः हसितवान्, तदा विष्णुः उक्तवान्, पश्यतु कथमस्ति नूतनं नाम। लक्ष्मी उक्तवती, तस्य भक्तस्य दर्शनं कर्तुम् इच्छामि। अस्तु, गच्छामः। अनन्तरं समीपं गत्वा विष्णुः किञ्चित् दूरे स्थितवान्। लक्ष्मी उक्तवान्, भवती गच्छतु, अनन्तरं पृच्छतु। लक्ष्मी गत्वा वदति, भवान् एतत् किं वदति? अनन्तरं सः दूरं गच्छतु, दूरं गच्छतु, कारणम् एकवारं विस्मृतवान् आसीत्, पुनः विस्मरामि चेत् किं भवति, अतः दूरं गच्छतु। लक्ष्मी पुनः वदति, अस्तु दूरं गच्छामि, परन्तु भवान् किं वदति इति? अरे भवती शृणोति किल, घमोचन घमोचन घमोचन, अर्थः कः? दूरं गच्छतु। तथापि अनन्तरमपि सः यदा न श्रुतवती, तदा कस्य स्मरणं करोति? अनन्तरं कोपेन सः उक्तवान्, भवत्याः पतिदेवस्य स्मरणं करोमि। गुजराती भाषायां उक्ति अस्ति के तारा वर्णु स्मरण करिए छे, जा तारा वर्ण याद करिए छे। तो वरः इत्युक्ते पतिः, अर्थात् यद् कोपे कोऽपि वदति, कोपेन महिला अस्ति चेत्, अथवा भवतः पितुः स्मरणं करोमि, गच्छतु। कोपेन सह तस्य मुखतः किम् आगतं? भवत्याः वरस्य स्मरणं करोमि। लक्ष्मी तु किं चिन्तितवती, वेशपरिवर्तनं कृत्वा गतवती आसीत्, एषः कथं ज्ञातवान् इति। अतः लक्ष्मी किमपि अपृष्ट्वा ततः प्रतिगतवती। विष्णु समीपं गत्वा उक्तवती, सः तु सर्वं जानाति, सः उक्तवान् भवतः स्मरणं करोमि इति। विष्णुः प्रसन्नः अभवत्, विष्णुः तु जानाति। आगत्य साक्षात् दर्शनं दत्तवान् तस्मै। अतः लक्ष्मीनारायणस्य दर्शनं सः कृषकः कृतवान्, तस्य गुरुः अपि न कृतवान् आसीत्, सः कृतवान्। आशयः कः अस्ति? यदा सः घमोचन अघमोचन इति आरब्धवान्, तदा सर्वान् विचारान् त्यक्तवान्। अन्यथा कृषि कार्यसमये अन्ये विचाराः न भवन्ति इति नास्ति। वयं कार्याणि कुर्मः, तदा मनसि शतं विचाराः आगच्छन्ति, परन्तु सः सर्वान् विचारान् त्यक्त्वा केवलं विष्णोः स्वरूपमपि न जानाति, केवलं नामस्मरणं कृतवान्। अतः एकस्य सन्यासिनः किञ्चित् कालस्य सङ्गेन सः निस्सङ्गत्वं, सांसारिक सर्व प्रकरणानां यः सङ्गः आसीत्, ततः सः कट ऑफ अभवत्। तत् कट ऑफ एव अस्ति, निस्सङ्गत्वं प्राप्तवान्। अतः निस्सङ्गत्वे किम् अभवत्? तस्य मनसि केवलम् ईश्वरं प्रति श्रद्धा। अतः प्रेम पवित्रं, तादृशं पवित्रं प्रेम कोऽपि आगच्छति चेत् द्रष्टुमपि न इच्छति। लक्ष्मी स्वयं आगता, तथापि द्रष्टुं न इच्छति, केवलम् ईश्वरस्य चिन्तनमेव। एवं निश्चलता एव तस्य सत्सङ्गत्वे निस्सङ्गत्वं प्राप्तं, निस्सङ्गत्वे निर्मोहत्वं प्राप्तं, निर्मोहत्वेन निश्चलतत्वं, निश्चलतत्वेन जीवन्मुक्तिः, ईश्वरस्य दर्शनम् अभवत्। अतः एवं सामान्य उदाहरणद्वारा वक्तुम् अहं प्रयासं कृतवान्, परन्तु एवं वयम् अवगन्तुं शक्नुमः। बहु धन्यवादः। नमस्ते स्वामीजी। एकं प्रश्नः अस्ति महोदय। तत्र भवान् उक्तवान्, तत्र भगवद्गीता श्रवणेन कुटुम्बस्य एव तत्र प्रभावः भवति इति। तत्र स्वयं शृण्मः वा अथवा अन्यान् अपि तत्र श्रावयितुं प्रेरयामः वा, कथं वा करणीयम् इति?
तत्र मम उदाहरणद्वारा तु किम् आसीत्, स्वयं श्रोतुम् आगताः। उदाहरणम् इदानीमपि ते सन्ति जनाः, कदाचित् गुजरातम् आगच्छति चेत् अहं मेलनं कारयामि। तत्र पूर्वं पुत्रवधू श्रोतुम् आरब्धवती। तत्र स्वश्रु इत्युक्ते सासु पुत्रवधू द्वयोः मध्ये प्रायः वारं वारं कमपि एकं विषयं स्वीकृत्य सासु तर्जयति स्म, एतदेवं करोतु एवं करोतु। स्वभावः पुत्रवधू शान्तप्रकृति, किञ्चित् आध्यात्मिक रुचिः। अतः सत्संगं प्राप्तवती यदा पुत्रवधू, तदर्थं यदा गतवती भगवद्गीता, तदा सत्संगद्वारा कथं व्यवहारः करणीयः इति पठितवती। अस्माकं मनसि कीदृशी भावना भवेत्, ज्येष्ठः कोपं करोति चेदपि कोपः कथम् आगच्छति, मनसि का स्थितिः भवति, किमर्थं कोऽपि अशान्तभावं किमर्थं गृह्णाति, कारणानि भवन्ति। यदि कारणानाम् अवलोकनं कुर्मः तर्हि तेषां कारणानां यदि अपसारणं कुर्मः तर्हि सः अपि शान्तः भवति। अतः मौनं सेवा करणीया, उपदेशः न करणीयः, एवं न वदतु एवं न करोतु, तदपेक्षया कथं न कुर्यात् इति समयं प्राप्य करणीयं। सा गृहे तथा व्यवहारम् आरब्धवती। यदा एवं व्यवहारम् आरब्धवती तदा मातुः किञ्चित् आश्चर्यम् अभवत्। या पुत्री मध्ये मध्ये वदति स्म एवं न करोतु, एतद् अयोग्यमस्ति, सा इदानीं किमपि न वदति, केवलं हसति, अनन्तरं सेवां करोति। अहं किमपि वदामि चेत् केवलं हास्यम् एव उत्तरं। तदा तस्याः आश्चर्यं यदासीत् तदर्थं सा अपि एकवारं स्वाध्यायं प्रति आगतवती। अनन्तरं तस्याः अपि मनसि रुचिः उत्पन्ना, निरन्तरं स्वाध्यायम् आगन्तुम् आरब्धवती। परिणामतः द्वयोः मध्ये इदानीं ट्यूनिङ्ग् अभवत्। तत् ट्यूनिङ्ग् दृष्ट्वा यः पुत्रस्य पिता अर्थात् श्वश्रुः पतिः, तस्य आश्चर्यम् अभवत्। अनन्तरं यदा तस्य आश्चर्यम् अभवत्, सः अपि सायङ्काले आफीस् कार्यं, सः आफीसर्, सचिवालय आफीसर् आसीत्। सायङ्काले 6:30 वर्गस्य आरम्भः भवति, सः किञ्चित् 6:20 तेषाम् आफीस् समाप्तिः भवति। शीघ्रं समाप्य अनुक्षणं सः अपि सत्सङ्गम् आगच्छति स्म, किञ्चित् 5 निमेषं विलम्बेन प्राप्नोति स्म, आरब्धवान्। एवं समग्र गृहस्य परिवर्तनं प्रत्यक्षमस्ति। सत्सङ्गद्वारा वयं शृणुमः कथं भगवद्गीता किमस्ति, जीवनशैली अस्ति, केवल आत्मज्ञानं नास्ति, कथं जीवनं जीवनीयम् इति प्रतिपदं प्रतिशब्दम् उपदेशः अस्ति। बहु उत्तमः ग्रन्थः अस्ति। जीवने एकवारं सर्वैः भगवद्गीतायाः सम्पूर्णश्रवणं निश्चयेन करणीयम्। 700 श्लोकानां श्रवणं यदि सम्यक् कोऽपि विद्वान् कारयति तर्हि वर्षत्रयं वर्षचतुष्टयं गच्छति उत्तमतया। सामान्यं पुस्तके लिखित अर्थं पठित्वा ज्ञानं न भवति, यतः प्रतिशब्दं जीवने कथं तस्य क्रियान्वयनम् इम्प्लिमेण्टेशन् अस्ति तद् बहु आवश्यकं भवति इति आशयः। जी, अन्यत् किमपि अस्ति? अद्य तु समयः जातः किल स्वामीजी, अद्य समापयामः। मया न दृष्टमेव 6:30 तत्र 4